अथ श्रीविष्णुसहस्रनामस्तोत्रम्। ॐ नमो भगवते वासुदेवाय। ॐ विश्वं विष्णुः वषट्कारो भूतभव्यभवत्प्रभु भूतकृत् भूतभूतभावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमं गतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नरसिंहः वपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशिवस्थानुभूतादिनिधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभुः शम्भुवादित्यपुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्त्वष्टस्तविष्टस्तविरो ध्रुवः आग्रह्य शाश्वतः कृष्णो लोहिताक्ष प्रतर्दनः प्रभुतः त्रिककुब्धामं पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठश्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्ष कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेता प्रजाभवः अह संवत्सरो व्याल प्रत्ययः सर्वदर्शनः अजः सर्वेश्वर सिद्धः सिद्धि सर्वादिरच्युतः वृषाकपिः मेयात्मा सर्वयोगविनिश्रितः वसुर्वसुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुविश्वयोनिः शुचिश्रवः अमृतः शाश्वतस्थाणुवरारोहो महातपः सर्वगः सर्वविद्भानु विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दशचतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुः जगदाद्विजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघः शुचिरुज्जितः अतीन्द्रः संग्रहः संगो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धि महावीर्यो महाशक्ति महाद्युतिः अनिर्देश्य वपु श्रीमान् मे आत्मा महदृद्धिः महेश्वासो महिर्भर्ता श्रीनिवास सताङ्गतिः अनिरुद्धसुरानन्दो गोविन्दो गोविदाङ्गपतिः मरीचिदमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभसुतपः पद्मनाभः प्रजापतिः अमृत्यु सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षण शास्ता विश्रुतात्मा सुरारिः गुरुः गुरुतमो धाम सत्य सत्य पराक्रमः निमिषो निमिषस्रग्विवाचस्पतिरुदारधिः अग्रणी ग्रामणी श्रीमन्यायुनेता समीरणः सहस्रमूर्ध विश्वात्मा सहस्राक्ष सहस्रपाद आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः अह संवर्तको वह्निरनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधृक् विश्वभुक् विभुः सत्कर्ता सत्कृतः साधु जह्नुः नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्ट शिष्टकृच्छुचिः सिद्धार्थ सिद्ध संकल्प सिद्धिद सिद्धिसाधनः वृषा हि वृषभो विष्णु वृषपर्वा वृषोदरः
वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः औजः तेजोद्युतिधरः प्रकाशात्मा प्रतापनः रुद्रस्पष्टाक्षरो मन्त्रः चन्द्रांशुभास्करद्युतिः अमृतांशोद्भवो भानुशशबिन्दुसुरेश्वरः औषधं जगतः सेतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथो पवनः पावनो नलः कामः कामकृत्कान्तः कामकामप्रदः प्रभु युगादिकृत् युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजितनन्तजित् इष्टो विशिष्टशिष्टेष्ट शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुमहीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपाङ्निधिरधिष्ठानमप्रमतः प्रतिष्ठितः स्कन्दः स्कन्दधरो धूर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकतारणः तारशूरशौरिजनेश्वरः अनुकूलशतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभोरविन्दाक्ष पद्मगर्भशरीरभृत् महर्धिरुद्धवृद्धात्मा महाक्षो गरुडध्वजः अतुलः शरभो भीमसमयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः वीक्षरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवान्वितशासनः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः परर्धि परमस्पष्टस्तुष्टपुष्टः सुभेक्षणः रामो विरामो वीरजो मार्गो नेयो नयोन्नयः वीरः शक्तिमतां श्रेष्ठ धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः कालः परमेष्टिपरिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणुप्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्तविष्टो भूधर्मयूपो महामखः नक्षत्रनेमि नक्षत्री क्षमक्षाम समीहनः यज्ञयुज्यो महीर्यश्च क्रतुः सत्रं शताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरो जितः क्रोधो वीरबाहुर्विदारणः स्वाप्नः स्ववशो व्यापी नैकात्मनैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मकृद्धर्मी सदसत्क्षरमक्षरम् अविज्ञाता सहस्रांशु विधाता कृतलक्षणः गभस्तिनेमि सत्त्वस्थः सिंहो भूतो महेश्वरः आदिदेवो महादेवो देवेशो देवभृत्कुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभूतभोक्ता कपीन्द्रो भूरिदक्षिणः सोमपोऽमृतपः सोमः पुरुजित् पुरुषोत्तमः विनयो जय सत्यसन्धो दष्टाह्य सात्वताङ्पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भोनिधिरनन्तात्मा महोदधिशयोऽन्तकः अजोर्महारस्वभाव्यो जितमित्रप्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गकृतान्तकृत् महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गम्भीरो गहनो गुप्तश्चक्रगदाधरः
वेदास्वाङ्गोजितः कृष्णो दृढसङ्कर्षणोच्युतः वरुणो वारुणो वृक्षपुष्कराक्षो महामनः भगवान् भगहानन्दी वनमालिहलायुधः आदित्यो ज्योतिरादित्य सहिष्णुगतिसत्तमः सुधन्वखण्डपरशुर्दारुणो द्रविणप्रदः दिवि स्पृक्सर्वदृग्व्यासो वाचस्पतिर्यो निजः त्रिसामसामगः साम निर्वाणं भेषजं भिषक् संन्यासकृच्छमः शान्तो निष्ठशान्तिपरायणं शुभाङ्गशान्तिदस्रष्टः कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिर्वर्ति निवृत्तात्मा संक्षेप्तक्षेमकृत् शिवः श्रीवत्सवक्ष श्रीवास श्रीपतिः श्रीमताङ्वरः श्रीधः श्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमन्लोकत्रयाश्रयः स्वक्ष स्वंग शतानंदो नंदिर्ज्योतिगणेश्वरः विजितात्मा विधेयात्मा सत्कीर्ति छिन्न संशयः उदीर्ण सर्वतः चक्षुरनिश शाश्वत स्थिरः भूषयो भूषणो भूत विशोकशोकनाशनः अर्चिस्मनर्चितो कुम्भ विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मृतविक्रमः कालनेमिनिहावीरः शौरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपालः कामिकान्तकृतागमः अनिर्देश्य वपुर्विष्णुवीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्म विवर्धनः ब्रह्मवृद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्रह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तवप्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिर्नामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनसुवनाहभिः सद्गति सत्कृति सत्ता सद्भूति सत्परायणः शूरसेनो यदुश्रेष्ठ सन्निवास सुयामुनः भूतावासो वासुदेव सर्वासु निलयोन्नलः दर्पः दर्पदो दृप्तो दूर्धरोऽथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तशतमूर्तिशताननः एकोनैकः स्वः कः किं यत्तत्पदमनुत्तमं लोकबन्धु लोकनाथो माधवो भक्तवत्सलः सुवर्णो वर्णो हेमांगो वरांगचंदनांगदिः वीरः विषमः शून्यो घृता क्षीरश्चलश्चलः अमानिमानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्य सत्यमेधाधराधरः तेजो वृषोद्युतिधर सर्वशस्त्रभृतांगवरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिः चतुर्बाहुः चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावः चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभांगो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजासनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्य सर्ववागीश्वरेश्वरः महाहृदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दपर्जन्यो पावनोन्निलः अमृतांशो मृतवपुः सर्वज्ञ सर्वतोमुखः
सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः न्यग्रोधोदुम्बरोश्वस्तचाणुरान्ध्रनिषूदनः सहस्रार्चि सप्तजीव सप्तेधा सप्तवाहनः अमूर्तिरनघोचिन्त्यो भयकृद्भयनाशनः अणुबृहत्कृशः स्थूलो गुणभिन्निर्गुणो महान् अधृतः स्वधृतः स्वास्य प्राग्वंशो वंशवर्धनः भारभृत्कथितो योगी योगीशः सर्वकामदः आश्रमः श्रमणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यधर्मपरायणः अभिप्रायः प्रियार्योः आहर् प्रियकृत् प्रीतिवर्धनः विहाय सद्गतिर्ज्योतिः सुरुचिधूतभुग्विभुः रविर्विरोचनः सूर्यः सवितारविलोचनः अनन्तो हूतभुक्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्णः सदामर्षि लोकधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरव्ययः स्वस्तिदः स्वस्तिकृत् स्वस्ति भुक् स्वस्ति दक्षिणः रौद्रकुण्डलीचक्रिविक्रम्यूर्जितशासनः शब्दातिगः शब्दशः शिशिरः शर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणाङ्वरः विद्वत्तमो वितभयः पुण्यश्रवणकीर्तनः उत्तरायणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरहारक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तः श्रीजितमन्युभयापहः चतुरश्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिभूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादि भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहास प्रजाघरः उद्वर्गः सत्पथाचारः प्राणदः प्रणवः पणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युर्जरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत् यज्ञकृत् यज्ञभुक् यज्ञसाधनः यज्ञान्तकृत् यज्ञगुह्यमन्नमन्नाद एव च आत्मयोनिः स्वयं जातो वैखानः सामगायनः देवकीनन्दनः स्रष्टा क्षितीशः पापनाशनः शङ्खभिन्नन्दकी चक्रिशाङ्ग धन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः ॐ सर्वप्रहरणायुधः इति।